Thank you.
Thank you.
दण्डिनीवः अस्ति, व्यजनम् अपि अस्ति, शिक्षकः अस्ति, छात्रः अपि अस्ति, आसन्दः अस्ति, उत्पीठिका अपि अस्ति, लेखनी अस्ति, टिप्पणीपुस्तिका अपि अस्ति, समीचीनं पुनः अहं न जानामि अस्मिन् परिसरे कति छात्राः
जाना संधि अहम न जानामि कहीं पर शिक्षका संधि अहम न जानामि ये जना बच्चों सर्वन आप तर कहाँ दिसे मुझे बाहर ये बच्चों हम न जानामि Gracias.
ಪ್ರಭುವತಿ ಶ್ರೇಷ್ಠವತಿ ಪ್ರೇಷಿಸ್ಯತಿ
एतस्य प्रयोगः कदा कथं भवति एकवारं सः गमिष्यति अहं गमिष्यामि सः पठिष्यति अहं पठिष्यामि सः लेखिष्यति अहं लेखिष्यामि सः वदिष्यति अहं वदिष्यामि सः खादिष्यति अहं खादिष्यामि स्पष्टमस्ति त्यक्ष्यामि क्षमां त्यक्ष्यामि सः त्यक्ष्यति अग्रे साहित्यं पठामि अहम् अफ्रीकायाः
देशस्य च साहित्यं पठिष्यामि च वन्दे भवति अतः पुनश्च अतः बोधं करोमि इच्छा अतः पठामि
अत्र उपवेशनव्यवस्था समीचीना अस्ति अतः अहम् उपविशामि यानम् अस्मि अतः अहम् इण्टर्नेटे पश्यामि अन्तर्जाले पश्यामि कुतः नास्ति ज्ञानम् अतः संसारे ज्ञानं नास्ति अतः अन्तर्जाले पश्यामि अतः अत्र आगच्छामि अत्र मानसिकता विकास मंत्रालय मां अत्र तक तीन दरारी